शुभमुहूर्तोऽस्तु शिव शिव शम्भोराग्नय प्रवर्धमानस्य कश्यप गोत्रोद्भवस्यामि चिन्तकाल वंशोद्भवस्य शुभवः गोत्रोद्भवस्य नामधेये चिन्तकाल वंशोद्भवस्य यजमानस्य नामधेयस्य नरसिंहराव नामधेयस्य धरोपति सुवर्णा नामधेयायः राजमणि नामधेयस्य अरिन्दबाबु नामधेयस्य रमादेवी नामधेयस्य श्रीनिवास नामधेयस्य श्रवंती नामधेयायः अशोक कुमार नामधेयस्य महेश्वरी नामधेयायः मनीश्वरी नामधेयस्य जानकी नामधेयस्य श्रावणी नामधेयस्य नामधेयस्य कल्याणी नामधेयस्य ఒకరు చెప్పుకున్నాం మన పేర్లు వినిపిస్తుంది 4 లయాలు వినిపిస్తున్నాయి लयानामधेयस्य तरुण नामधेयस्य यशवर्धन नामधेयस्य चेतन भानु नामधेयस्य निहाल साईवेल नामधेयस्य वेंकटेश नामधेयस्य ज्योति नामधेयस्य किशोर कुमार मनीष नामधेयस्य काव्या नामधेयस्य किशोर कुमार नामधेयस्य स्वप्ना नामधेयायः महित नामधेयस्य मानवी नामधेयस्य सतीश कुमार नामधेयस्य तुलसी नामधेयस्य मनवीर साई नामधेयस्य महावीर दत्त नामधेयस्य सहकुटुंबानां सपरिवाराणां ब्रह्मणे स्वाहा चंद्रोपदरणि नीलु दूयिंचंడి అందులో పదరండి मध्ये मध्ये पानयं समर्पयामि हस्तं पादौ प्रक्षालयामि फूलेन शुद्धाचमनं समर्पयामि डोर దగ్గర करना डोर దగ్గర ओके फलतांबूलान् समर्पयामि सुवर्ण पुष्प दक्षिणान् समर्पयामि गणपति हारति हिरण्यपात्रं मधो पुनर्धरादे महत्यो भारे एकदा ब्रह्मणं हरि एकदैव यजमानः सेवो दधाति सम्राज्यं राज्यं देवते रावण पुरुषे पदी पढ़ाचन पारमेश्चम राज्यम महाराज्यमाधिपत्यमयम् धनं बेट पुनः धनं बेट एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो धन्ति प्रचोदयात् मिन्त्यो ले मिन्त्यो मम देवता आराधना पूजया भगवान सर्वात्मकः सुप्रीताः सुप्रसन्न